येनाक्षरसमां नायमधिगम्यमहेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः येन धौतागिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। शब्दानुशासनम् महेश्वराणि सूत्राणि अ इ उन ऋलुक् एवं ऐ औ छाय वरट लण न्यमगणनम् जभै खडदश जवगडदश ख प च ट त चटतौ कपै शससर हल इति महेश्वराणि सूत्राणि। अथ अष्टाध्यायी सूत्रपाठः तृतीयोऽध्यायः द्वितीयः पादः। पूसर्वयोर्दारि सहोः वैष्णवी पूसर्वयोर्दारि सहोः पूसर्वयोर्दारि सहोः सर्वकूलाभ्रकरीशेषु कषः सर्वकूलाभ्रकरीशेषु कषः सर्वकूलाभ्रकरीशेषु कषः मेघर्ति भयेषु क्रियः मेघर्ति भयेषु क्रियः क्षेमप्रियमद्रेण च क्षेमप्रियमद्रेण च आशिते भुवः करणभावयोः आशिते भुवः करणभावयोः आशिते भुवः करणभावयोः संज्ञायां भृतृवृजिधारि सहितपिदमः संज्ञायां भृतृवृजिधारि सहितपिदमः संज्ञायां भृतृवृजिधारि सहितपिदमः गमश्च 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 अन्तात्यन्ताध्वदूरपारसर्वानन्तेषुड्डः अन्तात्यन्ताध्वदूरपारसर्वानन्तेषु डः अन्तात्यन्ताध्वदूरपारसर्वानन्तेषु डः आशिषि हनः आशिषि हनः आशिषि हनः अपेक्लेशतमसोः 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 कुमारशीर्षयोर्निनिः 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 लक्षणे जायापत्य जायापत्योष्टक लक्षणे जायापत्योष्टक लक्षणे जायापत्योष्टक अमनुष्यकर्तृके च अमनुष्यकर्तृके च अमनुष्यकर्तृके च शक्तौ हस्तिकपाटयोः शक्तौ हस्तिकपाटयोः शक्तौ हस्तिकपाटयोः पाणिघताडघौ शिल्पिनि पाणिघताडघौ शिल्पिनि पाणिघताडघौ शिल्पिनि आढ्यसुभगस्तूलपलितनग्नान्धप्रियेषु आढ्यसुभगस्थूलपलितनग्नान्धप्रियेषु आढ्यसुभगस्थूलपलितनग्नान्धप्रियेषु च्वर्थेष्वच्वौ क्रियः करणेऽख्युन् च्व्यर्थेष्वच्वौ क्रियः करणेऽख्युन् च्व्यर्थेष्वच्वौ क्रियः करणेऽख्युन् कर्तरि भुवः किष्णुच्कुखयौ
कर्तरि भुवः खिष्णुच खुकयौ कर्तरि भुवः खिष्णुच खुकयौ स्पृशोनुदके क्विन् स्पृशोनुदके क्विन् स्पृशोनुदके क्विन् ऋत्विग् दधृग् स्रग् दिग् उष्णिग् उष्णिग् उष्णिगञ्चुयुजि कृञ्चाञ्च ऋत्विग् दधृग् स्रग् दिग् उष्णिगञ्चुयुजि कृञ्चाञ्च ऋत्विग् दधृग् स्रग् दिग् श्रद्धिगुष्णिगञ्चुयुजि कृञ्चाञ्च त्यदादिषु दृशोनालोचनेकैच यदादिषु दृशोनालोचनेकैच यदादिषु दृशोनालोचनेकैच सत्सु द्विषद्रुह दुह युज विद भिदच्छिद जिनी राजामुपसर्गे पिक्विप सत्सु द्विषद्रुह दुह युज विद भिदच्छिद जिनी राजामुपसर्गे पिक्विप सत्सु द्विषद्रुह दुह युज विद भिदच्छिद जिनी राजामुपसर्गे पिक्विप भजोन्विहि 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 छन्दसि सहह छन्दसि सहः छन्दसि सहः वहश्च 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 कव्यपुरीश पुरीष्येषु न्युट् कव्यपुरीश पुरीष्येषु न्युट् कव्यपुरीश पुरीष्येषु न्युट् हव्येनन्तः पादम् हव्येनन्तः पादम् हव्येनन्तः पादम् जनसनखनक्रमगमोविट् जनसनखनक्रमगमोविट् अदोनन्ने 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 क्रव्येच क्रव्येच दुह दुह दुहः कप्घश्च दुहः कप्घश्च दुहः कप्घश्च मन्त्रे श्वेतवहोक्तशस्पुरोडाशोऽण्विन् मन्त्रे श्वेतवहोक्तशस्पुरोडाशोऽण्विन् मन्त्रे श्वेतवहोक्तशस्पुरोडाशोऽण्विन् अवेयजः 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 विजुपे छन्दसि विजुपे छन्दसि विजुपे छन्दसि आतोमनिन् क्वनिप्वनि वनिपश्च आतोमनिन् क्वनिप्वनिपश्च आतोमनिन् क्वनिप्वनिपश्च अन्येभ्योऽपि दृश्यन्ते अन्येभ्योऽपि दृश्यन्ते अन्येभ्योऽपि दृश्यन्ते क्विप्च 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 स्थकच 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 सुप्यजातौणिनिस्ताच्छील्ये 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 कर्तर्युपमाने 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 व्रते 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 बहुलमाभीक्ष्ण्ये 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 धन्यवादः। ये केऽपि वक्तुम् इच्छन्ति कृपया हस्तं प्रसारयन्तु। पीपल हू वांट टू रिसाइट प्लीज। निमित पटेल निमित पटेल आई हैव अनम्यूटेड यू वी आर अनेबल टू हियर यू। ओके अनम्यूटिंग नागश्री गणेश श्रूयते वा महोदय।
प्रथमाध्यायस्य द्वितीयः पादः आरम्भं करोतु। गाङ्गुटादिभ्यो निनित विजयित विभाषोर्णैः सार्वधातुकमपि विभाषोर्णोः विभाषोर्णोः सार्वधातुकमपित् असंयोगाल्लिट् कित् इङ्गी भवतिभ्यां च मृड मृद गुध कुश क्लिश वदवसक्त्वा रुद विद मुषग्रहि स्वपि प्रच्छस्तंश्च इको झल अलन्ताच्च लिंसि चावात्मनेपदेषु उश्च वागमः हनस्सि च यमो गन्धने विभाषोपयमने स्थाध्वोरिच्च नक्त्वा सिट् निष्टाशीङ्स्त्विदिमिदीक्ष्विदृशः नक्त्वा सेट से एकार इज दीर्घ इन संस्कृत नक्त्वा सेट् निष्टाशीङ्स्त्विदिमिदीक्ष्विदृशः मृषस्थितिक्षायाम् उदुपदाद्भावादिकर्मणोरन्यतरस्याम् पुङ्क्त्वा च नोपदात्तफान्ताद्वा वाञ्छिलुच्युतश्च युञ्छ्रितश्च तृषि मृषि कृषे काश्यपस्य रलो व्युपदाद्दलादेशंश्च ऊकालोज्झस्वदीर्घप्लुतः अचश्च उच्चैरुदात्तः नीच्चैरनुदात्तः समाहारस्वरितः तस्यादित उदात्तमर्धह्रस्वम् एकश्रुतिदूरात्सं बुद्धौ यज्ञकर्मण्यजपन्यूङ्कसामसु उच्चैस्तरां वा वषट्कारः विभाषा छन्दसि न सुब्रह्मण्यायां स्वरितस्य तूद्दात्तः देवब्रह्मणोरनुदात्तः स्वरितात् संहितायामनुदात्तानाम् उदात्तस्वरितपरस्य सन्नतरः इतः परमेव अस्तु धन्यवादः धन्यवादः सूर्यनारायण महोदय नमस्ते सर पूर्वं प्रथमाध्याये द्वितीयपादे पञ्चदशी सूत्राणि उक्तवान् अग्रे अग्रे शृणोमि अस्तु 1 to 51 सर आई हैव टू रीड फ्रॉम 1.2.51 ओके लुपि युक्त व्यक्ति वचने विशेषणानां छाजातेः अदशिष्यं संज्ञा प्रमाणत्वात् लुभ्योगा प्रख्यानात् योग प्रमाणे च तदभावे दर्शनं स्यात् प्रदान प्रत्ययार्थ वचनमर्थस्यान्य प्रमाणत्वात् कालोपसर्जने च तुल्यं जात्याख्यायामेकस्मिन् बहुवचनमन्यतरस्याम् अस्मदो द्वयोश्च फल्गुणि प्रोष्टपदानां च नक्षत्रे छन्दसि पुनर्वस्वोरेकवचनं विशाखयोश्च पुनर्वस्वोर् नक्षत्रद्वन्द्वे बहुवचनस्य द्विवचनं नित्यं स्वरूपाणामेकशेष एकविभक्तौ बुद्धौ यूना तल्लक्षणश्चेदेव विशेषः स्त्रीपुंवच्च पुमान् स्त्रिया भ्रातृपुत्रौ श्वश्रुदुहितृभ्यां नपुंसकेनैक वच्चास्यान्यतरस्यां पिता मात्रा श्वशुरः श्वस्रवा त्यदादीनि सर्वैर्नित्यं ग्राम्यपशुसङ्गेषु अतरुणेषु स्त्री धन्यवादः उत्तमरीत्या सिद्धतां कृत्वा उत्तमरीत्या पठितवान् धन्यवादः धन्यवादः सर् धन्यवादः धन्यवादः आण्ड्रू नमस्कारः सर् प्रथमाध्याये चतुर्थः पादः
Yes. Akadara deka sanya dipratishethe parankaryam yustriyakhyo nadi neyongvangstana vastri vami nitirasvascha chesho kyasaki patisamasa eva shashki yuktaschand siva prasvam lagu sanyoge guru. The hraswan lagu. Hraswan, hraswam anuswara is there, la is there. You can tell one more la with hraswal lagu. Hraswal, okay. Hraswal lagu. Now hraswal lagu is different. You should have the nasal sound there. Hraswal lagu. Hraswam, hraswal. Hraswal lagu. Hraswal lagu. Sanyoge guru. Dirghamcha. Yasmat pratyayavidisthadadi pratyayengam. Suptingantam padam. Nakhe. Siticha. Swadishvasarvanamastane. Yachipam. Tasamatvarte. Ayasmayadini chandasi. Bahushu bahu vachanam. Dvekayur dvyachaneka vachane. Karake. Dhruvamapade pa, dhruvamapaye padanam. Bhitrarthanam payahetuhu. Parajerasortaha. Varanarthanam eepsitaha. Antardhau yena darshanamichati. Akhyato payoge. Janikartu prakatihi. Uvaprabhavaha. Karmana yamapi praiti sasampradanam. Uchartanam priyamanaha. Shlagan hung stashapam neepsyamanaha. Dhare ruttamarnaha. Spraheripsitaha. Kutadruher shya suryarthanang yang pratikopaha. Kutadruhor pasishtayo karma. Radikshyor yasya viprashnaha. Patyang bhyam shubhapur vasya karta. Anupratigarnascha. Sadakatamankaranam. Divakarmacha. Parikrayane sampradanamanyatarasyam. Adharodikaranam. Adishing stasang karma. Abhinivishascha. Upan vadhyang vasaha. Kartaripsitamang karma. Yata yuktangcha nipsitam. Akatitangcha. Katibuddhi pratyavasanartha shabda karma karma kana madikarta sanau. Prakroranyatarasyam. Swatantra karta. Tatprayojako hetuscha. Pragrishvaran nipataha. Chadayo sattve. Pradayaha. Upasarga kriya yoge. Gatischa. Urya dichpida chascha. Anukaranangcha nitiparam. Dhanyavada Hanumanji. Oh, thank you, sir. From here, you can tell in the next class. Okay. Dhanyavada. Dhanyavada. Ishu Bhagini. Dvitiya Adhyayasya Tritiya Padaha Mahodaya. 21 to 41. Ittham Bhuta Lakshane. Sanyonyatarasyam karmani hetau akartarirne panchami vibhasha gune striyam shashti hetu prayoge sarvanam nastritiyacha apadane panchami anyaraditararte dikshabdan chuttarapada jahi yukte shashchatasartha pratyayena yena padvitiya prithak vinana bhistritiyanyatarasyam. Punaha. Prithak vinana bhistritiyanyatarasyam karane chastokal. Vadato. Karane chastokalpa krichra katipayasya sattva vachanasya durantikarthaihi shashthyanyatarasyam durarthikarthe bhyodvitiyacha
एक निमिष दूरांतिकार्थैः षष्ठ्यन्यतर संपूर्ण वदतु दूरांतिकार्थैः षष्ठ्यन्यतरस्यां दूरांतिकार्थैः एक निमिष दूरांतिकार्थेभ्यो द्वितीया च इति तत्र एकश्वासेन वदति दूरांतिकार्थैः इत्यत्र किमर्थं तत्र पास गतिः दीयते दूरांतिकार्थैः षष्ठ्यन्यतरस्यां दूरांतिकार्थैः षष्ठ्यन्यतरस्यां दूरांतिकार्थेभ्यो द्वितीया च सप्तम्यधिकरणे च यस्य च भावेन भावलक्षणं षष्ठी चानादरे स्वामीश्वराधिपतिदायादसाक्षिप्रतिभूप्रसूतैश्च आयुक्तकुशलाभ्यां च सेवायां यतश्च निर्धारणम् धन्यवादः धन्यवादः उत्तमरीत्या उक्तवती अभ्यासम् उत्तमरीत्या कृतवती धन्यवादः सर्वेभ्यः नमस्काराः कक्षा मध्ये समापयामः वेङ्कटेश्वरन् गोपाल श्वः अवश्यं दास्यामि चित्रा भगिनी श्वः अवश्यं दास्यामि निमित पटेल ऐ डोंट नो ऐ कैनॉट ऐ हैव अनम्यूटेड यू बट यू आर अनेबल टू टॉक यू शुड हैव वी हैव टू रिजॉल्व दिस येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः।